संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने त्वा प्रत्ययांतों के बारे में जानकारी प्राप्त की। इस पाठ में पहले उनके बारे में थोड़ा और अभ्यास करेंगे और बाद में कुछ विरोधार्थक शब्दों का भी अभ्यास करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। वयं संभाषणस्य अभ्यासं कुर्मः। पूर्वतनपाठे त्वा इत्यस्य अभ्यासं कृतवन्तः। तस्य पुनस्मरणं कुर्मः। अहं वाक्यद्वयं वदामि, भवन्तः एकं वाक्यं कुर्वन्तु। उदाहरणार्थं, बालकः शालां गच्छति, पुस्तकं पठति। बालकः शालां गत्वा पुस्तकं पठति। ज्ञातं वा? उत्तमम्। सः भजनं करोति, भोजनं करोति। सः भजनं कृत्वा भोजनं करोति। सज्जनः श्लोकं पठति, आहारं स्वीकरोति। सज्जनः श्लोकं पठित्वा आहारं स्वीकरोति। अहं फलं खादितवान्, जलं पीतवान्। अहं फलं खादित्वा जलं पीतवान्। सा पत्रं लिखितवती, प्रेषितवती। सा पत्रं लिखित्वा प्रेषितवती। भवान् धनं ददातु, पुस्तकं नयतु। भवान् धनं दत्त्वा पुस्तकं नयतु। वयं पठामः, लिखामः। वयं पठित्वा लिखामः। सः स्नानं करोति, भोजनं करोति। सः स्नानं कृत्वा भोजनं करोति। सः धनं ददाति, पुस्तकं स्वीकरोति। सः धनं दत्त्वा पुस्तकं स्वीकरोति। सः क्रीडति, पठति। सः क्रीडित्वा पठति। सः श्लोकं वदति, उपविशति। सः श्लोकं उक्त्वा उपविशति। सः चित्रं पश्यति, सन्तुष्टः भवति। सः चित्रं दृष्ट्वा सन्तुष्टः भवति। उत्तमम्। इदानीम् ईदृशवाक्यानाम् अभ्यासं कुर्मः। यथा, बालकः विद्यालयं गत्वा पुस्तकं पठित्वा गृहम् आगच्छति। वाक्ये त्वा द्वयम् अस्ति। तादृशवाक्यं वदन्ति वा? भवान् वदतु। अहं स्नानं कृत्वा पूजां कृत्वा विद्यालयं गच्छामि। उत्तमम्। अहं मन्दिरं गत्वा नमस्कारं कृत्वा गृहम् आगच्छामि। अहं क्रीडित्वा गृहं गत्वा मन्दिरं गच्छामि। शिशुः पतित्वा रोदनं कृत्वा गृहम् आगच्छति। उत्तमम्। अहं फलं खादित्वा जलं पीत्वा फलं खादित्वा जलं पीत्वा शालां गच्छामि। उत्तमम्। अहम् आपणं गत्वा धनं दत्त्वा पुस्तकं स्वीकरोमि। उत्तमम्। माता स्नानं कृत्वा पूजां कृत्वा आहारं स्वीकरोति। सः पठित्वा लिखित्वा शालां गच्छति। भवती वदतु। अहं चित्रमन्दिरं गत्वा चित्रं दृष्ट्वा गृहम् आगच्छामि। उत्तमम्। अहं सङ्गीतं श्रुत्वा ज्ञात्वा सन्तोषम् अनुभवामि। उत्तमम्। अहं प्रश्नं पृष्ट्वा उत्तरं ज्ञात्वा लिखामि। उत्तमम्। इदानीं वयं मिलित्वा एकैकं वाक्यं दीर्घं वदामः। भवान् आरम्भं करोतु। एकं त्वा भवति। अहं गृहं गत्वा स्यूतं स्थापयित्वा उत्तमम्। क्षीरं पीत्वा गृहपाठं लिखित्वा क्रीडित्वा प्रार्थनां कृत्वा भोजनं करोमि। उत्तमम्।
इदानीम् एकं वाक्यं समाप्तं। पुनः अन्यस्य वाक्यस्य आरम्भं करोति वा? अहम् उद्यानं गत्वा विहारं कृत्वा चलनचित्रं दृष्ट्वा भोजनालयं गत्वा चायं पीत्वा धनं दत्वा गृहं गच्छामि। उत्तमम्, उत्तमवाक्यं। भवान् आरम्भं करोतु अन्यस्य वाक्यस्य। अहं देवालयं गत्वा पुष्पम् अर्पयित्वा पूजां कृत्वा नीराजनं कृत्वा देवं नत्वा प्रसादं खादित्वा गृहम् आगच्छामि। उत्तमम्, उत्तमम्। इदानीं बन्धुवाचकशब्दान् जानीमः। रामस्य पिता दशरथः, रामस्य माता कौसल्या। रामस्य पिता दशरथः, रामस्य पिता दशरथः, रामस्य माता कौसल्या। मम पिता गणपतिः। भवतः पिता कः? मम पिता श्रीराम रेड्डी। उत्तमम्। भवतः पिता कः? मम पिता अनिल कुमारः। उत्तमम्। भवत्याः पिता कः? मम पिता शङ्करः। उत्तमम्। भवत्याः पिता कः? मम पिता चन्नगङ्गय्या। उत्तमम्। भवत्याः माता का? मम माता निर्मला। उत्तमम्। भवत्याः माता का? मम माता उषा। भवतः माता का? मम माता मंगला। उत्तमम्। भवतः माता का? मम माता मञ्जुळा। उत्तमम्। मम माता पार्वती। भवतः माता का? मम माता कलावाणी। उत्तमम्, उत्तमम्। द्रौपदी द्रुपदराजस्य पुत्री। इदानीं का कस्य पुत्री इति वदन्ति वा? वदतु। सीता जनकस्य पुत्री। उत्तमम्, दाक्षायणी दक्षस्य पुत्री। उत्तमम्। पार्वती पर्वतराजस्य पुत्री। लक्ष्मीः समुद्रराजस्य पुत्री। इंदिरा गांधी नेहरू महोदयस्य पुत्री। उत्तमम्। लवस्य पिता रामः, लवस्य पितामहः दशरथः, लवस्य पितामही कौसल्या। लवस्य पितामही कौसल्या। भवतः पितामहः अस्ति वा? मम पितामहः नास्ति। भवत्याः पितामही अस्ति वा? मम पितामही अस्ति। उत्तमम्, उत्तमम्। पाण्डुमहाराजस्य पुत्रः अर्जुनः, अर्जुनस्य पुत्रः अभिमन्युः, पाण्डुराजस्य पौत्रः अभिमन्युः। ज्ञातं वा? पाण्डुराजस्य पुत्रः भीमः, भीमस्य पुत्रः घटोत्कचः, पाण्डुराजस्य पौत्रः घटोत्कचः। पुत्रस्य पुत्रः पौत्रः, पुत्रस्य पुत्री पौत्री। लक्ष्मणस्य अग्रजः रामः, भरतस्य अग्रजः लक्ष्मणः, अर्जुनस्य अग्रजः भीमः, भीमस्य अग्रजः युधिष्ठिरः, रामस्य अनुजः लक्ष्मणः, रावणस्य अनुजा शूर्पणखा, दुर्योधनस्य अनुजा दुश्शला। भवतः अग्रजः अस्ति वा? मम अग्रजः अस्ति। अग्रजस्य नाम किम्? मम अग्रजस्य नाम अजयः। भवतः अग्रजः अस्ति वा? मम अग्रजः नास्ति। भवतः अग्रजः अस्ति वा? मम अग्रजः नास्ति। भवत्याः अग्रजः अस्ति वा? मम अग्रजः अस्ति। अग्रजस्य नाम किम्? मम अग्रजस्य नाम गुरुप्रसादः। अग्रजस्य नाम गुरुप्रसादः। मम अग्रजस्य नाम गुरुप्रसादः। भवत्याः अग्रजस्य नाम किम्? मम अग्रजस्य नाम तेजसः। उत्तमम्। अपने रिश्तेदारों के नाम संस्कृत में कैसे बताना है यह आप समझ गए।
हर एक संबंधी के लिए संस्कृत में अलग अलग शब्द है। युतकम पुरातन युतकम, युतकम पुरातन युतकम, नूतन युतकम, नूतन युतकम, पुरातन पुस्तकम, पुरातन पुस्तकम, नूतन पुस्तकम, नूतन पुस्तकम, पुरातन घटी, पुरातन घटी, नूतन घटी, नूतन घटी, मम गृहे नूतन कार्यानम् अस्ति, मम गृहे नूतन कार्यानम् अस्ति, भवतः गृहे किं नूतनम् अस्ति? मम गृहे नूतनं दूरदर्शनम् अस्ति। उत्तमम्, मम गृहे नूतना दूरवाणी अस्ति। उत्तमम्, मम गृहे नूतनं सङ्गणकम् अस्ति। उत्तमम्, मम गृहं नूतनम्। उत्तमम्, मम कङ्कणं नूतनम् अस्ति। उत्तमम्, मम घटी नूतना अस्ति। उत्तमम्, एषा मम नूतनसखी। उत्तमम्, उत्तमम्, मम घटी पुरातन घटी, मम घटी पुरातन घटी, मम घटी अपि पुरातन घटी। भवत्याः घटी अपि पुरातन घटी। मम गृहं पुरातन गृहम्। उत्तमम्, एतत् पुरातनकरवस्त्रम्। एषा पुरातनलेखनी। भवतः लेखनी नूतन लेखनी वा पुरातन लेखनी वा? मम लेखनी नूतन लेखनी। भवत्याः हारः नूतन हारः वा? मम हारः नूतन हारः। उत्तमम्, भवत्याः वस्त्रं नूतन वस्त्रं वा? आम्, मम वस्त्रं नूतनवस्त्रम्। भवत्याः घटी नूतन घटी वा पुरातन घटी वा? मम घटी नूतन घटी। उत्तमम्, पुरातनम नूतनम। ये दोनों विरोधार्थक शब्द हैं। इनका अर्थ तो आप जान ही गए होंगे। चषके किंचित जलम अस्ति, चषके किंचित जलम अस्ति, कूप्यां बहु जलम अस्ति, कूप्यां बहु जलम अस्ति, अहम किंचित जलम पिबामि। जलम इच्छति वा? हाँ, इच्छति। किंचित, भवती किंचित जलम पिबति वा बहु जलम पिबति वा? किञ्चित् जलं पिबामि। उत्तमम्, सः किंचित जलम पिबति वा बहु जलम पिबति वा? किञ्चित् जलम्। उत्तमम्, अहम बहु अन्नं खादामि। एषा बहु क्रीडति। अद्य बहु गृहपाठः अस्ति। अहं बहु वदामि। अहम बहु खादामि किंचित कार्यं करोमि। अहं बहु लिखामि किञ्चित् खादामि। अहं बहु लिखामि किञ्चित् वदामि। समुद्रे बहु जलमस्ति, नद्यां बहु जलमस्ति, नगरे बहु जनाः सन्ति। मम गृहे बहु जनाः सन्ति। मम कोशे बहु धनम् अस्ति। बहु किंचित। बहुत और कम, इस अर्थ में इन दोनों विरोधार्थक शब्दों का प्रयोग किया जाता है। एषः दण्डः ह्रस्वः अस्ति, एषः दण्डः दीर्घः अस्ति, ह्रस्वः अस्ति, दीर्घः अस्ति। रज्जुः ह्रस्वा अस्ति, रज्जुः ह्रस्वा अस्ति, रज्जुः दीर्घा अस्ति, एषा रज्जुः ह्रस्वा अस्ति, एषा रज्जुः दीर्घा अस्ति।
एतस्याः वेणी दीर्घा अस्ति, एतस्याः वेणी ह्रस्वा अस्ति, एतस्याः वेणी दीर्घा अस्ति, एतस्याः वेणी ह्रस्वा अस्ति। कस्याः वेणी दीर्घा अस्ति? मम वेणी दीर्घा अस्ति। कस्याः नासिका दीर्घा अस्ति? एतस्याः नासिका दीर्घा अस्ति। किं किं दीर्घमस्ति? गंगा नदी दीर्घा अस्ति। महात्मा गांधीजी मार्गः दीर्घः अस्ति। उत्तमम्। दण्डदीपं दीर्घः अस्ति। दण्डदीपः दीर्घः अस्ति। दण्डदीपः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। सर्पः दीर्घः अस्ति। गजस्य शुण्डः दीर्घः अस्ति। गजस्य शुण्डा दीर्घा अस्ति। वदतु। गजस्य शुण्डः दीर्घा अस्ति। शारदायाः शाटिका दीर्घा अस्ति। रामायणकथा दीर्घा अस्ति। अहं दीर्घं वाक्यं वदामि। उत्तमम् उत्तमम्। स्थूलः अस्ति, स्थूलः अस्ति, कृशः अस्ति, कृशः अस्ति। अत्र कः स्थूलः अस्ति? भवान् स्थूलः अस्ति। गजः स्थूलः अस्ति। मम सखी स्थूला अस्ति। मम पिता कृशः अस्ति। मम अनुजा कृशा अस्ति। उत्तमम्। गणेशस्य उदरं स्थूलमस्ति, गणेशस्य उदरं स्थूलम् अस्ति। भीमः कथमस्ति? भीमः स्थूलः अस्ति। बकासुरः? बकासुरः स्थूलः अस्ति। घटोत्कचः? घटोत्कचः स्थूलः अस्ति। कुम्भकर्णः? कुम्भकर्णः स्थूलः अस्ति। उत्तिष्ठतु। भवतः नाम किम्? मम नाम अरुणः। हस्तम् उपरि करोतु। अरुणस्य हस्तः कृशः अस्ति, अरुणस्य हस्तः कृशः अस्ति। अरुणस्य हस्तः कथमस्ति? मम हस्तः स्थूलः अस्ति, मम हस्तः स्थूलः अस्ति। ह्रस्व दीर्घ स्थूल कृश। इन विरोधार्थक शब्दों का अर्थ आप आसानी से समझ गए होंगे, इसीलिए हम फिर से उनके अर्थ विवरण का प्रयास नहीं करेंगे। इदानीम् एकं सुभाषितं शृणुमः। यस्य कृत्यं न जानन्ति मंत्रं वा मंत्रितं परे कृतमेवास्य जानन्ति स वै पंडित उच्यते। यस्य कृत्यं न जानन्ति मंत्रं वा मंत्रितं परे कृतमेवास्य जानन्ति स वै पंडित उच्यते। स वै पंडित उच्यते। सुभाषितस्य अर्थः एवमस्ति। महापुरुषाः किं कुर्वन्ति इति न वदन्ति, ते किं कार्यं कुर्वन्ति इति न वदन्ति, तेषां चिन्तन दिक् का इति न ज्ञायते, तेषां चिन्तन क्रमः अपि न ज्ञायते, परन्तु कार्यस्य अनन्तरं महत् फलं भवति।
तद्दृष्ट्वा तेषां कृतं ज्ञायते। ते किं कृतवन्तः इति फलस्य दर्शन अनन्तरं ज्ञायते। जो मनुष्य अपने कार्य तथा कार्य योजना के बारे में किसी को कुछ ज्ञात नहीं होने देता, अर्थात उसे पूर्ण रूप से गुप्त रखता है, कार्य के पूर्ण होने के बाद ही लोग उसे जान पाते हैं, ऐसे मनुष्य को ही विद्वान कहते हैं। अहम इदानीम एकां कथां वदामि। पुरातन काले एकः महाराजः आसीत्। सः चित्रकलां बहु प्रीणाति स्म। विशेषतः प्राकृतिकचित्रं तस्य बहु इष्टम्। एकदा सः चित्रं लेखितुं पर्वतस्य आरोहणं करोति। पर्वतस्य उपरि उपविशति। परितः सुन्दर प्राकृतिक दृश्यं। तस्य सन्तोषः भवति। सः लेखन सामग्रीः स्वीकरोति। सर्वं सम्यक् स्थापयति। चित्रलेखनस्य आरम्भं करोति। बहु सुन्दरतया चित्रं भवति। इतोपि वर्णः यत्र आवश्यकः तत्र सर्वत्र वर्णं लेपयति। महाराजस्य सन्तोषः भवति। परन्तु दूरतः कथं दृश्यते चित्रम् इति द्रष्टुं पृष्ठतः गच्छति। महाराजः एकं पदं, पदद्वयं, त्रीणि पदानि इति पृष्ठतः गच्छति। महाराजः चित्रमेव पश्यन् अस्ति। बहु सुन्दरदृश्यम्, आनन्दः भवति। इतोपि पृष्ठतः गच्छामि इति चिन्तयति। इतोपि पदद्वयं गच्छति, पश्यति, सुन्दरं दृश्यते। इतोपि पृष्ठतः गच्छति। परन्तु पृष्ठतः किञ्चित् दूरे एव एकः महान् खातः अस्ति। महान् खातः। यदि महाराजः पदद्वयं स्थापयति, महाराजः पतति। परन्तु तत्र एकः मेषपालः आगच्छति। सः पश्यति, अरे महाराजः पृष्ठतः गच्छति, तत्र महान् खातः अस्ति। इतः परं महाराजः पतिष्यति, अहं किमपि करोमि इति मेषपालकः चिन्तयति। किं करोमि? तदा तस्य प्रत्युत्पन्नमतित्वं कार्यं करोति। तस्य हस्ते दण्डः अस्ति। सः मेषपालकः दण्डं गृहीत्वा सम्यक् क्षिपति। चित्रस्य उपरि एव क्षिपति। चित्रं भग्नं भवति। महाराजस्य कोपः आगच्छति। मया बहु सुन्दर चित्रं लिखितं, बहु प्रयत्नं कृत्वा लिखितवान्, परन्तु एषः दुष्टः मेषपालः मम सुन्दर चित्रं नाशितवान्, तं मारयामि इति कोपेन मेषपालं पश्यति। मेषपालः भीत इव समीपे आगच्छति। तस्य भयं, महाराजस्य कोपः, इदानीं मां मारयति इति चिन्तयति। परन्तु तस्य अन्तरङ्गे एकं धैर्यमस्ति। महाराजा, भवान् सुन्दरचित्रं लिखितवान्, परन्तु भवतः पृष्ठतः एव महान् खातः अस्ति। परन्तु भवान् न दृष्टवान्। यदि एकं पदं पृष्ठतः स्थापयति, भवान् महति खाते पतति, भवान् मृतः भविष्यति। तादृश प्रसंगे मया किं करणीयम्? अहं चिन्तितवान्, दण्डं स्वीकृत्य चित्रं ताडितवान्। चित्रं नष्टं भवतु नाम, परन्तु अस्माकं महाराजः जीवतु। यदि महाराजः जीवति, सुन्दरचित्राणि बहूनि लेखितुं शक्नोति। यदि महाराजः न भवति, अस्माकं सर्वेषां महत् दुःखं भवति। महाराजस्य जीवरक्षणम् अस्माकं महत् कर्तव्यम्। तदर्थम् अहं दण्डेन चित्रं ताडितवान्। यदि दोषः अस्ति क्षाम्यतु भोः। मेषपालस्य वचनं श्रुत्वा महाराजस्य महान् सन्तोषः भवति। सः चिन्तयति, भगवान् एव एतं मेषपालं प्रेषितवान्। मम जीवरक्षणार्थं मेषपालं भगवान् एव प्रेषितवान् इति सन्तोषम् अनुभवति। मेषपालं गृह्णाति। मेषपाल, भवान् सामान्यः न, अद्भुतकार्यं कृतवान्।
मम जीवरक्षणं कृतवान्, मम महान् आनन्दः जातः, भवते अहं पुरस्कारं ददामि इति तस्य पुरस्कारं करोति। मेषपालस्य वचनं श्रुत्वा महाराजस्य महान् आनन्दः अभवत्। सः मेषपालम् अभिनन्दितवान्, स्व आस्थानं नीतवान्, बालकस्य पितरमपि आहूतवान्, बालकं पितरञ्च सत्कृतवान्, तयोः प्रोत्साहनं दत्तवान्, बालकं विद्याभ्यासार्थं प्रेरितवान्। अग्रे बालकः उत्तमविद्वान् भवति, स एव बालकः अग्रे महाराजस्य आस्थाने सचिवः अपि भविष्यति। कथायाः अर्थं ज्ञातवन्तः वा? धन्यवादः। नमो नमः।